ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् एते सहस्रमयुतं पाशा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनशश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च मरुतञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तैषु शिवतमा शिवं बभूवते धनुः शिवा शरव्याया तव तया नो रुद्रमृडय या ते रुद्र शिवा तनोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशं ताभिचाकशीः यामिषं गिरिशं हस्ते विभक्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि पुंसे पुरुषं जगत शिवेन वचसा द्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगद्वैक्ष्णवं सुमना असत अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषक अहीगश्च सर्वान् जन्मयन् सर्वाश्च यातु धान्यः असो व्यस्ताम्रो अरुणौ तव बृहस्मङ्गलः ये चेमागं रुद्रा अभितो दिक्षुषिता सहस्रतो वैशाखं हेडयीमहे असौर्यो वसर्पतिनीरग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः प्रमुञ्च तन्मनस्त्वमुभयोरात्मयोर्द्यान् याश्च ते हस्तैषवः पराता भगवो वप अवतत्यदनुष्वगं सहस्राक्षशतेषु ते निषेधशल्यानां मुखा शिवो नः सुमना भव विद्यन्तनः कपर्दिनो विशल्यो बाणवागम्भुता अनेशन्नशेषव आभुरस्य निषङ्गतिः या ते एतन्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्मयक्षया परिभुजा नमस्ते अस्त्वायुधाय नारदाय दुष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान् वृणक्तु विश्वतः अतो यैषु दिस्तवारे अस्मन्निदेहितम् शम्भवे नमः नमसे अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय द्विषीमते पथीनां पदये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो वनस्य हेत्यै जगत्
तां पदये नमो नमो रुद्राय तथा विनेक्षेत्राणां पदये नमो नमः सूताय हन्त्याय वनानां पदये नमो नमो रोहिताय सपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पदये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पदये नमो नमः कृष्णवीताय धावते सत्त्वनां पदये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पदये नमो नमः ककुबाय निषङ्गिणे सेनानां पदये नमो नमो निषङ्गिणै सुधिमते तस्कराणां पदये नमो नमो वञ्चते परिवञ्चते स्थायोनां पदये नमो नमो निचेरवे परिचरायारण्यानां पदये नमो नमः योजिकागुंसद्भ्यो मुष्णसां पदये नमो नमो श्रीमद्भ्यो नक्तञ्चरभ्य प्रकृन्तानां पदये नमो नमः उष्णेशिने गिरिचराय वृञ्चानां पदये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आधन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विशुदभ्यश्च वो नमो नमो सद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शिष्टद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गुणाभ्यश्च गंहतेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः शुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च द्वितिगण्ठाय च नमः कवर्तिने च प्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिबिविष्टाय च नमो नीढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नमः ओर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च परल्भाय च नमो जगन्याय च बुद्ध्याय च नमो सोप्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः ओर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः शवाय च प्रतिशवाय च नमः आशुषेणाय च श्रुताय च नमः शूराय च बभिन्नते च नमो वर्मिणे च वरोतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च वृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च सुधिमते च नमः तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सुरुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वश्याय च वश्याय च
नमो ज्ञेयाय च विद्युत्याय च नमः ईर्ष्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वासव्याय च वासवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयुष्कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च कुल्याय च नमः कार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आर्याय च लाद्याय च नमः शरस्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवत्याय च नमः किगुंसिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय च नमः सत्याय च गेह्याय च नमः काट्याय च वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च शोन्याय च नमः पर्ण्याय च कर्णशद्याय च नमो पगुरमाणाय च विघ्नते च नमः हिरते च प्रक्षितते च नमो वक्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वक्केभ्यो नमः आनिर्हतेभ्यो नमः आनीवक्केभ्यः द्रापे अन्धशस्वते दरिद्रं शीललोहिता येषां पुरुषाणां येषां पशूनां माभिर्मा रोमो येषां किञ्चनामवत या ते रुद्रशिवा तनो शिवा विश्वाह वेशजे शिवा रुद्रस्य वेशजे तया नो मृडजीवसे विवागं रुद्राय नवसे कपर्दिने शयद्वीराय प्रवरामहे मतिम् यदा नः समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृते क्षयद्वीराय नमसा विधेमते यच्चं जयोश्चमनुरायजे पिता तदश्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वदे पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुष्मानो गोषमानो अश्वेषु वीरिषः वीरान्मानो रुद्रभामितो वदे अविश्वन्तो नमसा विधेमते आरात्ते गोघ्न उपपूरुषज्ञे क्षयद्वीराय सुममस्मिते अस्तु रक्षा च नो अरिचते वक्रो यदा च न शर्म यच्छद्विवरः सुविश्रुतं गर्तसदं युवानं मृगन्नं भीम उपहत्तुमुग्रम् मृडादरिद्रे रुद्रस्तवानो अन्यं ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतेर्वणक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरामभवद्यस्तनुष्वमेव स्तोकायतनयाय मृडया मीनुष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधं निवाय कृत्यं वसानाचर पिनाकं विप्रदागहे विविधविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं चेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तवदेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अभिभूम्याम् तेषां सहस्रयोजनेव तन्वानि तन्मसे अस्मिन् महत्तिर्नवेन्तरिक्षे भवानि नीलग्रीवाश्रिकण्ठाः शर्वाः क्षमाचलाः नीलग्रीवाहितिकण्ठादिवगं रुद्रा उपश्रिताः
ये वृक्षेषु तस्मिञ्जरानीलग्रीवा विलोहिताः ये भूतानामधिपतयो विकासकवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये कथाम्बतिरक्षयायैलवृताय द्युमः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागंसश्च दिशो रुद्राविदस्थिरे तेषां सहस्रयोजने वधन्वानि तन्वसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामन्नं वातो वैषमिषवस्तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं विष्णो यश्च नो द्वेष्टिनं भोजं हे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षेयमामृतात् यो रुद्रोऽग्नव्यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमस्तु यस्विषुः सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्मामहेशो मनसाय रुद्रं नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यगं शिवा विमर्शनः येने सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानमयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः